श्रीगजाननस्तुतिः दण्डकारण्यं कृता श्रीगजाननस्तुतिः श्रीगणेशाय नमः दण्डकारण्यम् उवाच नमस्ते गजवक्त्राय गणेशाय महोदरा ब्रह्मणे ब्रह्मपालाय विघ्नेशाय नमो नमः हेरम्बाय चतुर्बाहो धराय कंजपाणये पाशाङ्कुशधरायैव परेशाय नमो नमः अनादये च सर्वेषामादिरूपाय ते नमः ज्येष्ठानां ज्येष्ठरूपाय ज्येष्ठाय वै नमो नमः स्वानन्दवासिने तुभ्यं सिद्धिबुद्धिवराय च सिद्धिबुद्धिप्रदात्रे ते मूषकध्वजिने नमः मूषकोपरि संस्थाय गणेशाय परात्मने नानामाया प्रचालाय मयूरेशाय ते नमः नायकानां विशेषेण नायकाय विनायक नायकैर्वर्जितायैव नायकत्वप्रदायिने विघ्नेशाय महाविघ्नधारिणे सर्वदायिने पददात्रे तथा हन्त्रे विघ्नेशस्ते नमो नमः अमेयशक्तये तुभ्यं सर्वपूज्याय ते नमः किं स्तौमि त्वं गणाधीश योगाकार स्वरूपिणम् अधुना वरदोषे त्वं तदा मे नाम सार्थकं कुरु नित्यं वस स्वामिन् मम देहे गजानन भक्तिं देहि त्वदीयां मे सदा ब्रह्म प्रकाशिने तेनाहं कृतकृत्यश्च भविष्यामि गजानन एवमुक्त्वा गणेशानं प्रणनाम कृताञ्जले भक्तिभावसमायुक्तं तञ्जगाद गजाननः श्रीगजानन उवाच त्वया कृतमिदं स्तोत्रं मदीयं सर्वसिद्धिदं भविष्यति महारण्य भुक्तिमुक्तिप्रदं परं त्वयुक्तं सफलं सर्वं भविष्यति सदा प्रियं मामेव सर्वभावेन भजिष्यसि न संशय नानावतारवांश्चैव त्वद्देहस्थोऽहमञ्जसा भविष्यामि गणेशोक्त्वां तदर्धे देव सत्तमः अतो गणेशक्षेत्रं तु दण्डकारण्यमुत्तमं सकलं तत्र सेवार्थं देवास्तस्य समाययो तेषां क्षेत्राणि देवेश दण्डकारण्यगानितो तेषु स्थिता विशेषेण भजन्ते गणनायकं सर्वेष्वरण्यदेशेषु गणेशः प्रतिष्ठते दण्डकारण्यमध्ये स विशेषेणावतारकृत् दण्डकारण्यकं सर्वं गणेशक्षेत्रमुच्यते मयूरक्षेत्रं तन्मध्ये भिन्नं स्वानन्दवाचकम् इति दण्डकारण्यं कृता श्रीगजाननस्तुतिः सम्पूर्णा।